सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा इति श्रीमद्भागवतमहापुराणं तृतीयस्कन्धः दशमोऽध्यायः। विदुर उवाच अन्तर्हिते भगवती ब्रह्मालोकापितामहः प्रजाः ससर्ज कतिधा दैहिकीर्मानसैर्विभुः ये च मे भगवन् पृष्टाः त्वय्यर्था बहुवित्तम तान् वदस्वानुपूर्व्येन छिन्दिन सर्वसंशयन्। सुत उवाच एवं संजोदितस्तेन क्षत्रा कौशारवो मुनिः प्रीतः प्रत्याहतान् प्रश्नान् हृदि स्थानात् भार्गव। मैत्रेय उवाच विरिञ्चोऽपि तथा चक्रे दिव्यं वर्षशतं तपः आत्मन्यात्मानमावेश्य यदाग भगवानजः तद्विलोक्याब्जसम्भूतो वायुना यदधिष्ठितः पद्ममम्बश्च तत्काल कृतवीर्येण कम्पितं तपसा येधमानेन विद्यया चात्मसंस्थया विवृद्धविज्ञानबलो न्यपाद्वायुं सहाम्बसा तद्विलोक्य वियद्भ्यापि पुष्करं यदधिष्ठितम् अनेन लोकान् प्राग्लीनान् कल्पितास्मीति चिन्तयते पद्मकोशं तदाविश्य भगवत्कर्म चोदितः एकं व्यभाङ्क्षेदुरुधा त्रिधा भाव्यं द्विसप्तधा एतावाञ्जीवलोकस्य संस्थाभेदः समाहृतः धर्मस्य ह्यनिमित्तस्य विपाकः परमेष्यसौ। विदुर उवाच यदात बहुरूपस्य हरेरद्भुतकर्मणः कालाख्यं लक्षणं ब्रह्मन् यथा वर्णयन्नः प्रभो। मैत्रेय उवाच गुणव्यतिकराकारो निर्विशेषो अप्रतिष्ठितः पुरुषस्तद्वुपाधानम् आत्मानं लीलया सृजते विश्वं वै ब्रह्म तन्मात्रं संस्थितं विष्णुमायया ईश्वरेण परिच्छिन्नं कालेन व्यक्तमूर्तिना यतेदानीं तदाग्रे च पश्चादभ्येतदीदृशं सर्गो नवविधस्तस्य प्राकृतो वैकृतस्तु यः कालद्रव्यगुणैरस्य त्रिविधः प्रतिसङ्क्रमः आद्यस्तु महतः सर्गो गुणवैषम्यमात्मनः द्वितीयस्त्वमगो यत्र द्रव्यज्ञानक्रियोदयः भूतसर्गस्तृतीयस्तु तन्मात्रो द्रव्यशक्तिमान् चतुर्थ इन्द्रियसर्गः यस्तु ज्ञानक्रियात्मकः वैकारिको देवसर्गः पंचमो यन्मयं मनः षष्ठस्तु तमसः सर्गो यस्त्वबुद्धिकृतः प्रभो षडिमे प्राकृताः सर्गाः वैकृतानपि मे शृणु रजो बाजो भगवतो लीलेयं हरिमेधसः सप्तमो मुख्यसर्गस्तु षड्विधः तस्तु शांचयः वनस्पत्योषधिलता त्वक्सारा वीरुदो द्रुमाः उत्स्रोदसस्तमः प्राया अन्तःस्पर्शा विशेषिणः तिरश्चामष्टमः सर्गः तो अष्टाविंशद्विदो मतः अविदो भूरितमसो ग्राण्यज्ञाहृत्य वेदिनः गौरजो महिषकृष्णः सूकरो गवयोरुरुः द्विषभाः पशवश्चेमे अवीरुश्रश्च सत्तमः खरोश्वाश्वतरो गौरः शरभश्चमरी तथा एते च एकशपाः क्षिप्तः शृणु पञ्चनकान् पशून्
श्वासृगालो वृको व्याघ्रो मार्जारः शशशल्लकौ सिंहः कपिर्गजः कूर्मो गोधा च मकरादयः शङ्खगृत्रवटश्येन बासभल्लूकबर्हिणः हंससारसचक्राह्व काकोलूकादयः खगाः अर्वाक्स्रोतस्तु नवमः क्षत्तर्येकविदो नृणां रजोऽधिकाः कर्मपरा दुःखे च सुखमानिनः वैकृतास्त्रय एवैते देवसर्गश्च सत्तम वैकारिकस्तु यः प्रोक्तः कौमारस्तु भयात्मकः देवसर्गश्चाष्टविदो विबुधाः पितरो असुराः गन्धर्वाप्सरससिद्धा यक्षरक्षांसि चारणाः भूतप्रेतपिशाचाश्च विद्याध्राः किन्नरादयः तशैते विदुराख्याताः सर्गास्ते विश्वसृत्कृताः अतः परं प्रवक्ष्यामि वंशान् मन्वन्तराणि च एवं रजः प्लुतसृष्टा कल्पादिष्वात्मभूर्हरिः सृजत्यमोघसङ्कल्पः आत्मैवात्मानमात्मना गुणव्यज्ञय एतस्मिन् मायावित्वात् तधीशितुः न पौर्वापर्यमिच्छन्ति नद्यां भ्राम्यद् भ्रमेरिव देवासुरादयः क्षत्तः कल्पेऽस्मिन् ये च कीर्तिताः त एव नामरूपाभ्याम् आसन्मन्वन्तरान्तरे। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे दशमोऽध्यायः। अथ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।